नमस्कारः। अद्य कक्षायाः शीर्षकं कर्मणा मूल्यं प्राप्तिः। एकदा सगवने एकः उग्रः सिंहः निवसति स्म। सिंहः सर्वदा एकस्य विशालस्य वृक्षस्य छायायाम् अपराह्ननिद्राम् अकरोत्। एकस्मिन् दिने एकः लघुः लीलामूषकः सिंहः दृष्ट्वा सिंहस्य घनाङ्गे क्रीडितुम् इष्टवान्। एतेन सिंहः निद्रायाः जागरणसमये क्लिष्टः अभवत्। सः मूषकं गृहीत्वा घोरं गर्जनं करोति स्म। सिंहः लघुमूषकं मर्दयितुम् उद्यतः आसीत्। भीतः मूषकः सिंहं प्राणान् रक्षितुं प्रार्थयति स्म। सः सिंहम् अवदत् यत् यदि सः स्वप्राणान् रक्षति तर्हि मूषकः कदाचित् प्रतिफलरूपेण तस्य साहाय्यं करिष्यति इति। मूषकस्य वचनं श्रुत्वा विनोदितः सिंहः मूषकस्य प्राणान् रक्षितुं निश्चितवान्। दिवसाः व्यतीताः। एकस्मिन् दिने सिंहः वने भ्रमति स्म। तदा लुब्धजाले गृहीतः। सिंहः साहाय्यार्थं गर्जति स्म। मूषकः सिंहस्य गर्जनं श्रुत्वा तस्य साहाय्यार्थं धावित्वा आगच्छत्। तस्य तीक्ष्णैः दन्तैः मूषकः जालं निकृतति स्म। दीर्घसंघर्षेण पश्चात् सः सिंहं रक्षितवान्। सिंहः मूषकस्य साहाय्यार्थम् अत्यन्तं धन्यवादं दत्तवान्। तदनन्तरं सिंहः मूषकः च परममित्रौ अभवताम्। नीतिः: न हि देहगतेन सत्यं यः पश्यति स युयुत्सु। कर्मणा तु महत्त्वं प्राप्यते यशो धर्मं च। धन्यवादः।